विधे सायन्तनस्यान्ते स ददस्तपोनिधिम् अन्वासितमरुन्धत्या स्वाहयेव हरिर्भुजम् विधेः सायन्तनस्य अन्ते सः ददर्श तपोनिधिम् अन्वासितम् अरुन्धत्या स्वाहया इव हविर्भुजम् इति पदच्छेदः ददर्श इति क्रियापदम् विधेः षष्ठी सायन्तनस्य इति षष्ठी अन्ते इति सप्तमी सः इति प्रथमा तदर्श क्रियापदं तपोनिधिं द्वितीया अन्वासितं द्वितीया अरुन्धत्या तृतीया स्वाहया तृतीया अव्ययपदं हविर्भुजं तृतीया सः ददर्श सः कः दिलीपः दिलीपः ददर्श कं ददर्श तपोनिधिं ददर्श तपोनिधयः सर्वेपि तत्र आश्रमस्थाः तपोनिधयः इदानीं कः अयं तपोनिधिः यं दिलीपः ददर्श इति पृष्टे अरुन्धत्या अन्वासितं तपोनिधिम् इत्यत्र विशेषणमस्ति तेन वयं जानीमः तपोनिधिः अत्र वसिष्ठं सूचयति तपोनिधिः वसिष्ठः अरुन्धत्या अन्वासितः अन्वासितः नाम तया सह उपविष्टवान् वसिष्ठः तया सह भार्यया सह उपविष्टवान् भार्या तमनु उपविष्टा इत्यर्थः सायन्तनस्य अन्ते सायन्तनस्य विधेः अन्ते कदा उपविष्टवान् सायन्तनस्य विधेः अन्ते सायङ्काले क्रियमाण अनुष्ठानानि सन्ति किल यथा सायं सन्ध्यावन्दनम् उपासनादिकम् अग्निहोत्रादिकं तदनन्तरं सायं प्रयुक्त जपादिकं सायं प्रयुक्त पठनादिकमपि पारायणादिकमपि भवति इति कृत्वा सायन्तनस्य विधेः कर्मानुष्ठानस्य अन्ते अरुन्धत्या अन्वासितं तपोनिधिं कथमिव हविर्भुजं स्वाहया अन्वासित हविर्भुक् नाम अग्निः हविर्भुक् नाम होमाग्निः होमाग्निः स्वाहया स्वाहा होमाग्नेः पत्नी स्वाहा स्वाहा इति उच्चारणं कृत्वा हविः दीयते आहुतिः अग्नौ आवर्ज्यते इति वयं जानीमः इति कृत्वा स्वाहा तस्य पत्नी भवति स्वाहया अन्वासितः हविर्भुक् अस्ति तादृशम् अग्नितेजस्वी अग्निरिव महातेजस्वी आसीत् वसिष्ठः इति अत्र ध्वन्यते उपमेया तस्य वर्चस्त्वं तस्य तेजस्वित्वम् एतत् सर्वम् अत्र प्रकट्यते स्वाहया अन्वासितं हविर्भुजम् इव अरुन्धत्या अन्वासितं तपोनिधिं सायन्तनस्य विधेः अन्ते सः दिलीपः ददर्श इति तात्पर्यमस्ति अत्र सः राजा सायन्तनस्य सायं भवस्य सायं चरम् इत्यादिना ट्युल् प्रत्ययः ट्युल् नाम तन प्रत्ययः विधेः जप होमाद्यनुष्ठानस्य अन्ते अवसाने अवसाने नाम अन्ते अरुन्धत्या अन्वासितं पश्चात् उपवेशनेन उपसेवितम् इत्यर्थः सायंकाल अनुष्ठाने
पत्न्याः सहचारित्वं न भवति इति कृत्वा तदनन्तरं शिक्षा एव करोति तदनन्तरं तस्मै वसिष्ठाय पार्थक्येन आसनं गृहीत्वा स्थापयति तत्र वसिष्ठः उपविशति तदनु सा अपि तस्य पार्श्वे उपविष्टा भवति इति कृत्वा एव तत्र अन्वासितम् इति तत्र पदप्रयोगः पश्चादुपवेशनेन उपसेवितं कर्मणिक्तः उपसर्गवशात् सकर्मकत्वम् अन्वास्यैनाम् इत्यादिवत् उपपद्यते तपोनिधिं बलिष्ठं स्वाहया स्वाहादेव्या अथाग्नायी स्वाहा हुतभुक्प्रिया इत्यमरः अग्नायी स्वाहा हुतभुक्प्रिया इत्येते सर्वे पर्यायवाचिनः स्वाहा इत्यस्य अन्वासितं हविर्भुजमिव ददर्श समित्पुष्पकुशाग्न्यम्बु मृदन्नाक्षतपाणिकः जपहोमं च कुर्वाणः नाभिवाद्यः द्विजो भवेत् इति विधिरस्ति एतस्य अर्थः समित्पाणिः स्यात् कश्चित् ब्राह्मणः समित्पाणिः स्यात् पुष्पपाणिः स्यात् कुशपाणिः दर्भपाणिः स्यात् अग्नेः पुरतः उपविष्टः स्यात् अग्निकर्म कर्तुम् अम्बु सन्ध्यावन्दनादिकं कर्तुम् उपविष्टः सन्ध्यावन्दनं कुर्वाणः भवति मृत् स्वीकृत्य उपविष्टः अक्षतपाणिकः एतादृशद्विजः न अभिवाद्यः तदा नमस्कारः न कर्तव्यः कोऽपि पूजां कुर्वन्नस्ति गृहे आगतः तस्य तदानीं नमस्कारं न कर्तव्यं ते नमस्कारः न कर्तव्यः इति नियमः भवति यदा सन्ध्यावन्दनं वयं कुर्मः तस्मिन् समये नमस्कारं वयं न स्वीकुर्मः कोऽपि आगत्य नमस्कारं कर्तुम् इच्छति चेत् सन्ध्यावन्दनं कृत्वा सन्ध्यावन्दनं समाप्येव तदनन्तरं पूजां समाप्येव तदनन्तरम् इति अस्ति होमादिकं कुर्वाणः स्म तदापि एवमेव समित्पुष्पकुशाग्नि अम्बु मृद् अन्न अक्षतपाणिकः जपहोमं च कुर्वाणः नाभिवाद्यो द्विजो भवेत् इति अनुष्ठानस्य मध्ये अभिवादननिषेधात् विधेः अन्ते ददर्श इत्युक्तम् अत्र सूक्ष्मविषयः रहस्यविषयः कः इति पृष्टे प्रायेण वयं पूजासमये किं कुर्मः षडङ्गादिन्यासं कुर्मः षडङ्गादिन्यासं कृत्वा अस्माकम् अङ्गेषु देवताः स्थापयामः देवतानाम् आह्वानं कृत्वा आवाहनं कृत्वा अकुष्ठाभ्यां नमः तर्जनीभ्यां नमः मध्यमाभ्यां नमः इति उग्रीष्वपि देवताः स्थापिताः भवन्ति इति कृत्वा यः पूजां करोति सः अपि देवतास्वरूपः भवति इति कृत्वा तदा अस्माभिः न नमस्कार्यः इत्येव तत्र सूक्ष्मविषयः अभिवादनिषेधात् निषेधः अस्मिन् अर्थे निषेधः विधेरन्ते ददर्श इत्युक्तम् अन्वासनं च अत्र पतिव्रता धर्मत्वेनोक्तं न कर्माङ्गत्वेन विधेरन्ते इति कर्मणः समाप्त्यभिधानात् अभिधानं नाम वचनं स्टेट्मेण्ट् इत्यर्थः अवमण्ट् इति वदामः किल अवमण्ट् स्टेट्मेण्ट् अभिधानम् अभिधानात् since it is stated here that विधेरन्ते एव अन्वासितः अरुन्धत्या वसिष्ठः आसीत् इति कृत्वा तस्याः कर्माङ्गत्वं नास्ति परन्तु पतिव्रता धर्मत्वमेव इति स्पष्टं भवति वल्लभाचार्यः किं वदति विधेयस्थायन्तरस्यान्ते तदर्श तपोनिधिम् अन्वासितम् अरुन्धत्या स्वाहयेव हरिर्भुजम् राजा वसिष्ठम् अद्राक्षीत् अद्राक्षीत् इति दृष्पस्य धातोः लुङ्लकारस्य प्रथमपुरुषैकवचनं
अद्राक्षीत् इति। प्रादोषिकस्य नाम सायन्तनस्य। प्रदोषो नाम रजनीमुखः, रात्रिमुखः इत्यर्थः। प्रादोषिकस्य प्रदोषपूजा, प्रदोषकालभवस्य होमादिकर्मणः समाप्तौ सेवितं स्वभार्यया अरुन्धत्याख्यया अग्निमिव स्वाहाख्यया भार्यया सेवितम् इत्यर्थः। पुनरेकवारं पठामः श्लोकम्। विधेः सायन्तनस्यान्ते सर्वदर्श तपोनिधिम् अन्वासितमरुन्धत्या स्वाहा एव हविर्भुजम्।